ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु शैक्षिकप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र चतुस्त्रिंशः पाठः गतपाठः प्रवृत्तः। चतुस्त्रिंशे पाठे अस्मिन् सर्वादौ तावत् अस्माभिः तत्र कलापिनोन इति सूत्रगतः विचारः कृतः। तत्र कालापाः इति रूपं तु साधितमेव, कलापिना प्रोक्तम् अधीयते कालापाः। ततः परं तस्मिन्नेव प्रयोगे कलापिन् अण इत्यवस्थायाम् इन् इति तत्र इनण्यनपत्ये इत्यनेन प्रकृतिभावं प्राप्नोति, परन्तु तस्य लोपः अपेक्षितः इति कृत्वा तत्र वार्तिकम् आरभ्यते। नान्तस्य टिलोपे सब्रह्मचारि पीठसर्पिकलापि कौथुमि तैतिलि जाजलि लाङ्गलि शिलालि शिखण्डि सूकर सद्मसुपर्णामुपसङ्ख्यानम् इति। तेन नाम अस्मिन् वार्तिके कलापिन् इत्यस्य शब्दस्यापि अन्तर्भावात् प्रकृते विद्यमानस्य इन् इत्यस्य प्रकृतिभावो न भवति, लोप एव भवति। एवमेव अस्मिन् शब्दे अस्मिन् वार्तिके ये अन्येपि शब्दाः सङ्कलिताः वर्तन्ते तेषां शब्दानामपि उदाहरणानि अस्माभिः दृष्टानि। ततः परं तत्र सूत्रं पठितं छगलिनो ढिनुकु इति। तस्य च अर्थः तत्र दृष्टः। छगलिन् इति शब्दात् ढिनुक् इति प्रत्ययो भवति, छगलिना प्रोक्तम् इत्यस्मिन् अर्थे। अतः छगलिना प्रोक्तम् अधीयते इति आहत्य तद्विषयतामपि स्वीकृत्य वयं तत्र छागलैनः इति उदाहरणं बहुवचने निर्मामः। छगलिना प्रोक्तम् अधीयते ये ते छागलैनो भवन्ति इति तत्र साधितं। ततः परं पाराशर्यशिलालिभ्यां भिक्षुनटसूत्रयोः इति तत्र सूत्रं पठितं। तेन तत्र पाराशर शब्दात् नैव पाराशर्य इत्यस्मात् पाराशर्य इति शब्दात् शिलालिन् इति च शब्दात् भिक्षुसूत्रार्थे नटसूत्रार्थे च गम्यमाने तेन प्रोक्तम् इत्यस्मिन् अर्थे णिनि प्रत्ययो भवति इति अर्थः सूत्रस्य दृष्टः। अतः पाराशर्येण प्रोक्तं भिक्षुसूत्रम् अधीयते पाराशरिणो भिक्षवः इत्येकम् उदाहरणं। ततश्च शैलालिन् तत्र एवं शिलालिना प्रोक्तं नटसूत्रम् अधीयते ये जनाः ते शैलालिनः नटाः भवन्ति। ये नटाः ते नटाः शैलालिनः नटाः भवन्ति इति अपि अस्माभिः उदाहरणान्तरं तत्र साधितं। ततश्च कर्मन्दकृशाश्वादिनिः इति सूत्रं पठितं। तत्र कर्मन्देन प्रोक्तं भिक्षुनटसूत्रम् इत्यस्मिन् अर्थे कृशाश्वेन प्रोक्तं भिक्षुनटसूत्रम् इत्यर्थे च तृतीयान्तात् इनि प्रत्ययः भवति इति तस्य अर्थः दृष्टः। ततः तत्र उदाहरणानि क्रमशः अस्माभिः निर्मितानि। कर्मन्देन प्रोक्तम् अधीयते कर्मन्दिनः भिक्षवः। ततश्च कृशाश्वेन प्रोक्तम् अधीयते कृशाश्विनो नटाः इति। ततः परं
अन्यस्य भिन्नस्य अर्थस्य आरम्भः अस्माभिः कृतः तेनैकदिक इति सूत्रेण। तत्र तेन सह एकस्यां दिशि विद्यमानम् इत्यस्मिन् अर्थे तृतीयान्तात् यथाविहितं प्रत्ययाः भवन्ति इति अर्थः दृष्टः। सुदाम्ना अद्रिणा एकदिक्सौदामनी इति तु उदाहरणं तत्र दृष्टम्। ततश्च तसिश्च इति सूत्रं पठितम्। तत्र तेनैकदिक् इत्यस्मिन् अर्थे एव तृतीयान्तात् तसिः प्रत्ययः भवति इति तस्य अर्थः। पीलुमूलेन एकदिक् पीलुमूलतः इति उदाहरणं तत्र साधितम् अस्माभिः। ततः परम् उरुसो यच्च इति सूत्रं पठितम्। तस्मादपि यत् प्रत्ययः भवति तस्मात् यत् प्रत्ययो भवति च तसि प्रत्ययोऽपि भवति। अतः तत्र उरुसा एकदिक उरस्यः इत्येकम् उदाहरणं यति तसि तु उरस्तः इति अपरम् उदाहरणं साधितम्। ततश्च सूत्रान्तरं पठितम्। उरुसो यच्च नैव अग्रिमं सूत्रम् उपज्ञाते इति पठितम्। अत्र तेन इत्यस्य अनुवृत्त्या तेन उपज्ञातम् इत्यस्मिन् अर्थे तृतीयान्तात् यथाविहितं प्रत्ययाः भवन्ति इति अर्थः दृष्टः। पाणिनिना उपज्ञातं पाणिनीयम् इति रूपं साधितं। ततश्च कृते ग्रन्थे इति सूत्रान्तरम् अग्रिमं सूत्रं पठितम्। तेन कृतः ग्रन्थः इत्यस्मिन् अर्थे तृतीयान्तात् यथाविहितं प्रत्ययाः भवन्ति इति तस्य अर्थः दृष्टः। उदाहरणञ्च वररुचिना कृतः ग्रन्थः वाररुचो ग्रन्थः इति पठितम्। ततः परं संज्ञायाम् इति सूत्रम् अस्माभिः आरब्धम्। तत्र तेन इत्यस्य एव अनुवर्तनं भवति। सूत्रार्थश्च दृष्टः। तेन कृतम् इत्यर्थे संज्ञायां तृतीयान्तात् यथाविहितं प्रत्ययाः स्युः इत्यर्थः। गतपाठस्य अन्ते एषा एव च पङ्क्तिः अस्माभिः पठिता। का नाम संज्ञायाम् इत्यस्य सूत्रार्थः कः? तेन कृतमित्यर्थे संज्ञायां तृतीयान्तात् यथाविहितं प्रत्ययाः भवन्ति इति। एवं खलु? संज्ञायाम् इति सूत्रम् अस्माभिः पठ्यमानं वर्तते। अस्य सूत्रार्थः केवलः अस्माभिः गते पाठे चर्चितः अस्ति, तावदेव। एवञ्च अयं तद्धितेषु शैषिकप्रकरणस्य 34 पाठः सम्पन्नः। इदानीं तावत् तद्धितेषु शैषिकप्रकरणस्य अस्य 35 पाठः आरब्धो भवति। 35 पाठे अस्मिन् तदेव संज्ञायामिति सूत्रस्थः यः विचारः अवशिष्टः वर्तते तं विचारम् आदाय वयम् अग्रे प्रवर्तामहे। तत्र किं कथयति चेत् ग्रन्थे इति नानुवर्तते तदाह अग्रन्थार्थमिति नाम प्रकृतसूत्रं प्रति कृते ग्रन्थे अस्मात् ग्रन्थे इत्यस्य अनुवर्तनं न भवति। अतः एव मूले उक्तं किम् अग्रन्थार्थम् इदं नाम तेन कृतः ग्रन्थः इति अर्थेन तेन कृतः अथवा तेन कृतम् इत्यस्मिन्नेव अर्थे अत्र प्रत्ययो भवति। एवं खलु? तर्हि तत्र उदाह्रियते किं पश्यन्तु। मक्षिकाभिः कृतं माक्षिकं मधु। इदं मधु तादृशं मधु वर्तते यद् मधु मक्षिकाभिः कृतं वर्तते। वा न वा? मक्षिकाणां समूहं पश्यामः खलु। पुष्पेभ्यः रागविशेषं
सङ्कलय्य ततः परं तत्र तस्य रागविशेषस्य संस्कारविशेषं स्वकीये निर्मिते गृहे कृत्वा तस्य द्रव्यभूतस्य रागस्य एव मधुत्वेन परिवर्तनं कर्तुं किञ्चन सामर्थ्यं प्रकृतिद्वारा मधुमक्षिकाभ्यः प्रदत्तं वर्तते। एवं खलु? अतः तत्र तेन कृतः इत्यस्मिन् अर्थे परन्तु संज्ञा गम्यमाना स्यात् इत्युच्यते। इदं मधु कीदृशं वर्तते? माक्षिकं मधु वर्तते इत्युच्यते। अतः मधु काचित् संज्ञा वर्तते एव, अतः तद् वक्तुम् अत्र माक्षिकं रूपं साध्यते प्रकृते च। तदेव नाम इदं यत् सूत्रम् अस्माभिः पठितं संज्ञायां तेन किमुक्तं यथा विहितं प्रत्ययाः स्युः इति उक्तं। तर्हि प्रकृते संज्ञायाम् इति यत् सूत्रम् अस्माभिः पठितं तेन सूत्रेण मक्षिका इति शब्दात् तृतीयान्तात् मक्षिकाभिः कृतम् इति खलु उक्तं। तर्हि तृतीया अस्ति तत्र अण् इति प्रत्ययो भवति। कथं? मक्षिका अण् इति स्थितिः जायते। अणित्वात् आदिवृद्धिः। माक्षिका अण्, अणः अ एव अवशिष्यते। माक्षिका अ, एवं खलु? ततः यस्य चैतन्येन षकारोत्तरवर्तिनः आकारस्य लोपः। माक्षिक अमाक्षिक सु अं पूर्वरूपादिकं विधाय माक्षिकम् इति रूपं सिद्धं भवति। समीचीनम्। एवमेव अन्यानि अपि उदाहरणानि भवितुम् अर्हन्ति, परन्तु संज्ञा तत्र विवक्षणीया, संज्ञा गम्यमाना स्यात्, अन्यथा न। समीचीनम् इति अयं विशेषः एतत् सूत्रगतः वर्तते। इदानीम् अग्रिमं सूत्रं पश्यामः। अग्रिमं सूत्रं वर्तते कुलालादिभ्यो वुञ् इति। तत्र कुलालादिभ्यः इति एकं पदं वर्तते। पञ्चमी विभक्तेः बहुवचनान्तम् इदं पदं भवति। ततः वुञ् इति प्रथमं पदम् इति द्वितीयं पदं वर्तते। प्रथमान्तं प्रथमाविभक्तेः एकवचनं तत्र भवति। एवं खलु? कथं विग्रहः? तेन कृते संज्ञायाम् इति शेषपूर्णम् इति व्याख्याता कथयति। अस्तु, नाम ततः पूर्वं कुलालादिभ्यः इत्यस्य विग्रहः खलु ज्ञेयः इति मया उक्तं। विग्रहः समानः अस्माकं श्रुतपूर्वः, नाम एतादृशाः विग्रहाः शतशः एतावता कृताः स्युः। अस्तु, तर्हि कुलालः आदिः येषां ते कुलालादयः तेभ्यः कुलालादिभ्यः एवं रीत्या बहुव्रीहिः यत्र उच्यते। प्रकृते मुञ् इति तु प्रथमान्तं वर्तते। तदुक्तमेव। ततः अत्र संज्ञायाम् इत्यस्य सूत्रस्य अनुवर्तनं भवति। तैनैकदिक इत्यस्मात् सूत्रात् तेन इत्यनुवर्तते। कृते ग्रन्थे इत्यस्मात् सूत्रात् कृते इत्यनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा शेषे एतत् सर्वमपि अत्र लभ्यते। तत्र मूले उच्यते किं? तेन कृते संज्ञायाम्। तदेव, नाम क्रमशः किं किम् अनुवर्तते तत् कथयन्नस्ति। तेनैक इत्यस्मात् तेन तद् उक्तमेव पूर्वं। नाम यद्यद् अनुवर्तते तत्तदेव उच्यमानं वर्तते। कृते ग्रन्थे इत्यस्मात् कृते संज्ञायाम् इत्यपि अनुवर्तते। तर्हि सूत्रार्थः आहत्य कथं कर्तव्यः इति चेत् कुलालादिगणे पठितेभ्यः शब्देभ्यः तेन कृतः इत्यस्मिन् अर्थे अथवा तेन कृतम् इत्यस्मिन् अर्थे तत्र
वुञ् इति प्रत्ययो भवति संज्ञायां गम्यमानायाम् इत्युच्यते। तर्हि इति तु सूत्रस्य अर्थः। इदानीम् उदाहरणानि द्रष्टव्यानि, परन्तु उदाहरणानां दर्शनात् प्राक् वयं गणपाठं सकृत् पश्यामः। नाम अस्मिन् गणे के शब्दाः पठिताः वर्तन्ते। कः गणः इति चेत् अयं कुलालादिगणः। तत्र उच्यते कुलालः, कुलाल, वरुड, चाण्डाल, निषाद, कर्मार, सेना, सिरीन्ध्र, सिरिध्रि, सैरिन्ध्र, देवराज, पर्षत्, पारिषत्, वधू, रुरु, रुद्र, अनडुः, ब्रह्मन्, कुम्भकार, श्वपाक इति इमानि तत्र शब्दस्वरूपाणि अस्मिन् कुलालादिगणे वर्तन्ते। समीचीनम्। इदानीम् उदाहरणं तत्र साधनीयं। किं कथयति व्याख्याता? किमपि न कथयति। एकस्य उदाहरणस्य विषये अत्र उच्यते। मूले पश्यन्तु, कुलालेन कृतं कौलालम् इति। नाम इदम् उदाहरणं तत्र व्याख्याने न स्पृष्टं। तत्र तु अग्रिमं यद् उदाहरणं वर्तते वारुडकम् इति विषये उक्तं। तत्र इदं तु यद् रूपम् उक्तं वर्तते, किं कौलालं, तस्य तु अस्माभिः रूपसिद्धिः कर्तव्या। कौलालकं कुलालेन कृतम् इति खलु अर्थः स्वीकृतः भविष्यति। अतः कुलालेन कृतम् इत्यस्मिन् अर्थे कुलालादिभ्यः वुञ् इत्यनेन सूत्रेण वुञ् इति प्रत्ययो भवति। कुलाल वु स्थाने अकादेशः, कुलाल अक, लकारोत्तरवर्तिनः अकारस्य लोपः, कुलाल अक, कुलालक, सुप्रत्ययः सस्यऋत्वे सस्य अमि पूर्वरूपे च सति कुलालकम् इति रूपं सिद्धं भवति। नैव प्रकृते वुञ् इति खलु विहितः, अतः आदिवृद्धिरपि भविष्यति ञितम् आश्रित्य, तद्धितेषु चामादेः इत्यनेन। अतः कौलालकम् इत्यपि तत्र रूपं भवति। एवमेव तत्र कश्चन अन्यः अपि शब्दः वर्तते, वरुडशब्दः इति। तत्र कथयति व्याख्याता विशेषेण, वरुडो जातिविशेषः। वरुडः कश्चन जातिविशेषः वर्तते। तर्हि कथं विग्रहः? तदेव वरुडेन कृतम् इत्यस्मिन् अर्थे कुलालादिभ्यो वुञ् इत्यनेन सूत्रेण तत्र वुञ् इति प्रत्ययो भवति। अतः वरुड वुञ्, वरुड अक, तत्र आदिवृद्धिः वारुड अक, दकारोत्तरवर्तिनः अकारस्य लोपः, वारुड अक, वारुडक, सु अम्पूर्वरूपं वारुडकम् इति रूपं तत्र भवति। एवं खलु? ततः एतदुदाहरणद्वयमेव अस्मिन् सूत्रे उदाहृतं चर्चितम्। एतावानेव च प्रकृते अस्ति कश्चन विशेषः। अधुना तावत् अग्रिमं सूत्रं वयं प्रविशामः। अग्रिमं सूत्रं वर्तते एवं, किम्? क्षुद्राभ्रमरवटरपादपादै इत्यस्ति अग्रिमं सूत्रम्। तर्हि कथम् अस्य पदस्य विग्रहः तत्र कर्तव्यः इति चेत् सूत्रस्य पदपरिचयः आदौ ज्ञातव्यः। तत्र क्षुद्राभ्रमरवटरपादपात् इति एकं पदं वर्तते, पञ्चमी विभक्तेः एकवचनान्तम् इदं पदं भवति। ततः ऐ इति प्रथमान्तं वर्तते। तत्र
क्षुद्रा भ्रमरवटरपादपादै नाम तत्र प्रथमस्य पदस्य विग्रहं कुर्मः। क्षुद्राश्च भ्रमरश्च वटरश्च पादपश्च क्षुद्रा भ्रमरवटरपादपं तस्मात् क्षुद्रा भ्रमरवटरपादपात् एवं समाहारयोगद्वन्द्वः प्रकृते भवति। क्षन्तव्यः, समाहारद्वन्द्वः अत्र भवति। समीचीनं। ततः प्रकृते किं किम् अनुवर्तते तद् द्रष्टव्यं। व्याख्याता कथयति तेन कृते संज्ञायामिति शेषपूरणम्। मूले तेन कृते संज्ञायाम् अर्थात् तेनैकदिक् इत्यस्मात् तेन कृते ग्रन्थे इत्यस्मात् कृते संज्ञायाम् इत्यपि तत्र संज्ञायाम् इति सूत्रमेव अत्र साक्षात् अनुवर्तते, यत् पूर्वं पठितम् अस्माभिः। तर्हि तत्र केन प्रत्ययेन भाव्यम् इत्यपि अस्ति खलु। क्षुद्रा भ्रमरवटरपादप इत्येतेभ्यः शब्दस्वरूपेभ्यः तेन कृतम् इत्यस्मिन् अर्थे ऐं इति प्रत्ययो भवति। ऐं इति सूत्रे एव उक्तः वर्तते। क्षुद्रा भ्रमरवटरपादपात् ऐं इत्यस्ति। एवं खलु। अतः योऽयम् ऐं तस्मिन् परतः तस्य ङित्वात् आदिवृद्धिः क्षुद्राभिः कृतं क्षौद्रम् इति खलु उदाहरणं साधनीयमस्ति। प्रथममेव उदाहरणं तत्र प्रदत्तं क्षुद्राभिः कृतं क्षौद्रम् इति। तर्हि क्षुद्रा इति शब्दात् प्रकृते ऐ इति प्रत्ययो भवति। औत्सर्गिकः अण् अत्र प्राप्यमाणः आसीत्, परन्तु तत्र ऐ एव भवति। अयावादः क्रियते स्वरे विशेषः। यद्यपि अणिसति अपि तदेव रूपम्, ऐ सत्यपि तदेव रूपं, तथापि तत्र ऐ यदा परतः भवति तर्हि ङिदाश्रितस्वरूपं तत्र लब्धं भवति। एवं किल। तर्हि क्षुद्रा ऐ आदिवृद्धिः क्षौद्रा आलोपः क्षौद्र क्षौद्रा सु पूर्वरूपम् इत्यादिकञ्च विधाय क्षौद्रम् इति रूपं तत्र सिद्धं भवति। सम्यक्। क्षुद्राशब्दस्य च अर्थाः अस्माभिः प्राक्तनेषु सूत्रेषु अपि पठिताः वर्तन्ते। सूत्रकारेण साक्षात् स्वयमेव क्षुद्रशब्दस्य तत्र अर्थः वा अथवा विवेचनं वा कृता वर्तते। सम्यक्। ततः कथयति तेन कृते संज्ञायामिति शेषपूरणम् इत्युच्यते। अस्मिन् विषये अस्माभिः दृष्टमेव। अग्रे उच्यते क्षुद्राः मधुमक्षिकाः। मधुमक्षिकाः याः भवन्ति तास्तु क्षुद्राः भवन्ति, अथवा तासां कृते एव अत्र उच्यमानं वर्तते। अतः उदाहरणम् अत्र इदं सिद्धं। किं क्षुद्राभिः कृतं क्षौद्रम् अर्थात् मधुमक्षिकाभिः कृतम् इत्यर्थः। एवं खलु। इदानीम् अन्ये के शब्दाः सन्ति सूत्रे इति चेत् तत्र भ्रामरं एवं भ्रामरं वाटरं पादपम् एते सन्ति। क्षुद्रा भ्रमरवटरपादपादै इति खलु उक्तं। तर्हि तत्र भ्रामरम् इति सूत्रं रूपं सिद्ध्यति, यतः क्षौद्रम् इति साधितं। कथं भ्रामरं, कथं तस्य विग्रहः इति चेत् तत्र भ्रमरैः कृतम् इत्यस्मिन् अर्थे भ्रमर इति शब्दात्
ऐं सति भ्रामरम् इति रूपं सिद्धं भवति। ततश्च अग्रिमं रूपं तत्र वर्तते वाटरम् इति। तत्र एवं वाटरम् इत्यस्य नाम रूपसिद्धिः कथं कर्तव्या इति चेत् तदेव वटरैः कृतं कुक्कुटस्य नाम भवति वटरः इति, तैः कृतं वाटरं भवति। ऐं सति आदिवृद्ध्यादिकं वयं जानीमः एव। ततः परं सूत्रे परिगणितः क्षुद्रवाचकः भ्रमरवाचकः वटरपादपादै वटरवाचकः शब्दः अथवा वटरशब्दः यः वर्तते अथवा तत्र पादप इति च यः शब्दः वर्तते, तस्मात् प्रकृते तद् ऐ इति प्रत्ययो भवति। अतः क्षुद्राः एवं किल, नाम क्षौद्रम् इति रूपं साधितं, तदनन्तरं भ्रामरम् इति साधितं, वाटरम् इति साधितम्, इदानीं पादपम् इति साधनीयं। वटरेण कृतः अथवा वटरैः कृतः इत्यस्मिन् अर्थे तु तत्र वाटरम् अथवा कृतम् इत्येव स्वीकर्तव्यं, नपुंसकलिङ्गे एव स्वीकर्तव्यम् अथवा पुल्लिङ्गे एव स्वीकर्तव्यमिति नास्ति। क्षौद्रं भ्रामरं वाटरं, द्वितीयः शब्दः भ्रमरे इति अस्ति खलु, तद्विषये अपि उदाहरणं दृष्टं। भ्रमरेण कृतं भ्रामरं, वटरेण कृतं वाटरम्, एवमेव अग्रे पादपम् इत्यस्ति खलु, पादपेन कृतं तत् पादपम् इत्युच्यते, एवं खलु। तर्हि सूत्रे विद्यमानेभ्यः शब्देभ्यः सर्वेभ्यः अपि ऐं प्रत्ययः विशेषेण अस्माभिः दृष्टः। अस्मिन् ऐं परतः आदिवृद्ध्यादिकमपि दृष्टम्, इमानि रूपाणि च साधितानि, एतावानेव विशेषः अस्मिन् सूत्रे च वर्तते। ततः प्रकृते सूत्रम् आरभ्यते। तच्च भवति एवं। कथम्? तस्येदम् इति। एवं खलु। तत्र सूत्रेऽस्मिन् द्वे पदे स्तः, तस्य इति एकं पदम्, इदम् इति च पदान्तरम्। सम्यक्। तस्य इति षष्ठ्यन्तं पदं भवति, इदम् इति तु प्रथमान्तं पदं भवति। तत्र तद्धितप्रकरणे वयम् असकृत् तस्येदम् इति सूत्रम् एतावता शृण्वन्तः आगताः स्मः। तस्य साक्षात् पठनं तु अधुना क्रियते। अपि च प्राक्तनप्रकरणेषु यदि काश्चन स्पष्टताः कर्तुम् अवशिष्टाः स्युः, तासाम् अपि अत्र स्पष्टीकरणं भविष्यति। तत्र प्रकृतसूत्रं प्रति किं किम् अनुवर्तते तद्द्रष्टव्यम्। सामान्याः अधिकाराः ये तद्धितेषु सर्वत्र भवन्ति, प्रायशः ते अत्रापि सन्ति एव। के? यथा तस्य क्षन्तव्यः प्रत्ययः परश्च प्रातिपदिकात्, एवं खलु। ततश्च तद्धिताः प्राग्दीप्यतोण्, एवञ्च इदं समर्थानां प्रथमाद्वा शेषे, एतत् सर्वमपि लभ्यते।
ततः सूत्रार्थः कर्तव्यः। व्याख्यातारं पश्यन्तु, कथयति इदम् इत्यर्थे षष्ठ्यन्तात् अणादयः साधारणप्रत्ययाः स्युः इत्यपि योजनीयम्। अस्यां पङ्क्तौ स्युः इति न पश्यामि अहं, तद् अस्माभिः स्वसकाशात् वाक्यसम्पूर्त्यर्थं योजनीयम्। अणादयः प्रत्ययाः स्युः। कथयति राष्ट्रावार इत्यादिभिः विशिष्य विहिताः घादयश्च प्रत्ययाः यथा विहितं स्युः इत्यर्थः। अग्रे कथयति, अवगता खलु पङ्क्तिः, नाम विशिष्टाभ्यः परिगणिताभ्यः प्रकृतिभ्यः परिगणिताः प्रत्ययाः शेषाधिकारे ये उक्ताः ते तस्येदम् इत्यस्मिन् अर्थे अपि भवेयुः। प्रकृतयो न परिगणिताः, प्रत्ययाः अपि न परिगणिताः, परन्तु ताभ्यः प्रकृतिभ्यः तस्येदम् इति अर्थः विवक्ष्यते यदि, तर्हि औत्सर्गिकः अण् तु भवत्येव। अग्रे कथयति अत्र शेषे इत्यनुवृत्तम्, एवं खलु, शेषे इत्यस्य अनुवृत्तिः प्रकृते अपि भवति। अग्रे कथयति ततश्च अपत्यादिचतुरर्थ्यन्तार्थेभ्यः अन्येषाम्, एवं खलु, नाम अपत्याधिकारात् आरभ्य अस्माभिः प्रत्ययाः पठिताः, क्व यावत् चतुरर्थ्यन्तार्थेभ्यः, चतुरर्थ्य तदेव तदस्यास्तस्मिन् इति मतु इति न, तदस्यास्तीति देशे तन्नाम्नि, तस्य निवासः अदूरभवश्च इत्यादयः अर्थाः पठिताः खलु। चत्वारः अर्थाः पूर्वं पठिताः खलु। सोऽस्य निवासः इत्यपि तत्र एकः, नैव तस्य निवासः इति, सोऽस्य निवासः तु अत्र पठितः, भेदः अस्ति। तदस्मिन्नस्ति इति देशे तन्नाम्नि अदूरभवश्च तस्य निवासः, अथवा मया वैपरीत्येन उक्तं, तदस्मिन्नस्ति इति देशे तन्नाम्नि तस्य निवासः, तेन निवृत्तं तस्य निवासः अदूरभवश्च। अधुना स्मृताः मया चत्वारः अपि। उच्यते अपत्यादिचतुरर्थ्यन्तार्थेभ्यः, नाम अपत्याद्यर्थादारभ्य अदूरभवश्च एतावत्पर्यन्तं तेभ्यः अन्येषां शेषभूतसर्वविशेषाणां, नाम शेषे ये अन्ये अत्र अस्माभिः पठिताः एतावत्पर्यन्तं सामान्यविशेषरूपेण प्रत्ययार्थत्वं लभ्यते। नाम सामान्यविशेषरूपेण प्रकृते एतेन प्रत्ययविधानं क्रियते इति एतादृशः अर्थः प्रकृते शेषग्रहणसामर्थ्यात् अस्य सूत्रस्य सम्प्राप्तो भवति। अर्थात् नाम अग्रिमां पङ्क्तिमपि पठित्वा ततः पश्चादेव कथयिष्यामि। किं कथयति, अपत्यादिनां तु केनापि रूपेण इदं शब्दार्थत्वम् इति, नैव, किं पुनः पठन्तु अवधानेन, अपत्यादिनां तु न केनापि, न इत्यपि अस्ति, न केनापि, न केनापि रूपेण इदं शब्दार्थत्वम् इति तस्यापत्यम् इत्यत्रोक्तं। नाम एतेनैव सूत्रेण अपत्यादिनामपि इदं तत्र अपत्यादिनामपि ग्रहणं भवति, अथवा एतेनैव निर्वाहो भवति इति युक्त्या तत्रैव अस्माभिः प्रतिपादितं वर्तते। वृद्धान्यस्य प्रयोजनम् इति वार्तिके पठितमासीत् खलु, तद् अत्र स्मर्तव्यं। तर्हि एतावता किं नाम, किमपि नास्ति, अयमेव विषयः अत्र वक्तुमिष्यते व्याख्यात्रा, नाम अपत्याधिकारादारभ्य चातुरर्थिकपर्यन्तं यावत् ये अर्थाः पठिताः तेभ्यः तस्मात् अग्रे शैशिके प्रकरणे, शैशिकप्रकरणम् अस्माभिः यतः आरब्धः ततः आरभ्य
याः प्रकृतयः परिगणिताः तेभ्यश्च ये प्रत्ययाः परिगणिताः तेभ्यः तत्र ते प्रत्ययाः नाम ताभ्यः प्रकृतिभ्यः ते प्रत्ययाः भविष्यन्ति इति। ततः पूर्वम् अपत्याधिकारस्था व्यवस्था वा अथवा तदेव चातुरर्थिकप्रकरणं यावत् या व्यवस्था उक्ता मध्ये रक्ताद्यर्थप्रकरणादिभिः सा तु व्यवस्था प्रकृते न प्रवर्तते इत्युच्यते। इति अस्तु। इति तु कश्चन सैद्धान्तिकः विशेषः उक्तः। उदाहरणानि तु द्रष्टव्यानि खलु। एवं खलु। अतः उदाहरणानि भवन्ति एवम्। एकमेव उदाहरणं दत्तम्, उपगोरितम् औपगवम् इति। असकृत् इदम् उदाहरणम् अस्माभिः पूर्वं साधितं भिन्नेषु अर्थेषु, परन्तु सद्यः तस्येदम् इत्यस्मिन् अर्थे वर्तते। उपगोः अपत्यमपि औपगवः भवति इति पूर्वं पठितं, परन्तु उपगोः इदम् इत्यपि औपगवं भवति इति तत्र उच्यते। एवं खलु। ततः प्रकृते अग्रे वार्तिकं पठिष्यते। ततः पूर्वम् एकः विषयः अत्र स्मारयितुमिष्यते। अस्माभिः कुलालादिगणः पठितो वा? कुलालेन कृतं कौलालकं वारुडकम् इति सत्यं गणपाठः कृतः किल? तत्र कुलाल वरुड चाण्डाल निषाद कर्मार सेना सिरिन्ध्री सिरिध्री सैरिन्ध्री देवराज पर्षत् परिषत् वधू रुरु आमां पठितः स्मर्यते अधुना। रुद्र अनडुः ब्रह्मन् कुम्भकार श्वपाक एवमेव। अस्तु, एवमेव मनसि विस्मरणं किञ्चित् जातमासीत्, अतः पुनः उक्तं। भवतु नाम। आं, तर्हि तस्येदम् इति सूत्रे तु अयं विषयः सम्पन्नः। अग्रे इदानीं वार्तिकम् अत्र अस्ति, तत् पठनीयं वर्तते। वार्तिकं कथम् एवं वर्तते, किं च तद् इति चेत् तत्र उच्यते वहेस्तुरणिच्चेति इत्यस्ति वार्तिकं। व्याख्याता कथयति वार्तिकमिदं नाम इदं वार्तिकं भवति। वार्तिकस्य पदच्छेदः द्रष्टव्यः। तत्र प्रथमं पदं भवति वहेः इति। एवं खलु। ततः द्वितीयं पदं भवति वहेः इत्यत्र वहि इति इकानिर्देशः कृतः वर्तते। वः प्रापणे इति धातुः भवति। इकानिर्देशः तस्य इकानिर्देशपरस्य अस्य शब्दस्य पञ्चमी विभक्तेः एकवचनं भवति अत्र। क्व वहेः इति। तदनन्तरं तुः, द्वितीयं पदं किं भवति? तुः इति। तद्विषये व्याख्याता कथयति, पश्यन्तु। तुरिति तृन्द्रजोः सामान्येन ग्रहणं नाम तृ इति ऋवर्णान्तः यः शब्दः तस्य ऋकारान्तस्य पञ्चम्यामपि भवति तुः इति, षष्ठ्यामपि भवति तुः इति। परन्तु प्रकृते तुः इति पञ्चम्यन्तं ग्राह्यं। नाम वः धातोः विहितः यः तृच् तस्मात् किमपि भवति। अग्रे उच्यते तुः सूत्रे अग्रे उक्तम् अण इट् च। अग्रिमं पदम् अण इति वर्तते, तत् प्रथमान्तं वर्तते। इट् च, इट् इत्यपि प्रथमान्तं वर्तते। च इत्यपि, इति तु अव्ययं वर्तते। आहत्य कति पदानि सन्ति अस्मिन् वार्तिके? वहेः, तुः, अण, इट् च आहत्य पञ्चपदानि अस्मिन् वार्तिके वर्तन्ते।
इदानीं वार्तिकस्य अर्थः उच्यते व्याख्यात्रा। पश्यन्तु किं कथयति। वः धातोः विहितः यः तृप्रत्ययः तस्मात् अण् स्यात् तृप्रत्ययस्य इडागमश्च इति खलु। नाम तृप्रत्ययान्तः अपि च तृ इत्यनेन तृन्नपि गृह्यते तृजपि गृह्यते इत्यपि तत्र बुद्धौ स्थापनीयं खलु। तर्हि तृ इत्यनेन तत्र तृचः तृ वा अथवा तृणः यः तृ वा यः धातोः विहितः वर्तते, यतः उभौ अपि एतौ धातोः विधीयेते, तादृशान्तात् तृप्रत्ययान्तात् वः धातोः अणप्रत्ययः इडागमश्च भवति। कस्मिन् अर्थे? अर्थः स एव अस्ति। कः? तस्येदं, तन्न विस्मर्तव्यम्। अर्थः तस्येदमित्येव वर्तते। अपि च अण् इत्यस्मात् अण् पूर्वेण, तत्र अण् पूर्वेण सिद्धः इड्विध्यर्थम् अनूद्यते। अग्रे पङ्क्तिः अस्ति। वार्तिकस्य अर्थस्तु दृष्टः, अग्रे सैद्धान्तिकः कश्चन विचारः कः नाम तत्र अण् पूर्वेण सिद्धः, नाम अण् प्रत्ययः तु पूर्वेण एव सिद्धः। केन? तस्येदम् इड्विध्यर्थम् अनूद्यते। नाम इड् विधानार्थं प्रकृते अण् इति पुनः उच्यते। नाम अणि सति तृ इत्यस्य इडागमः भवति इति। अन्यस्मिन् प्रत्यये परतः कदाचित् अयम् इडागमः नापि स्यात् इत्युच्यते। एवं खलु। ततः अग्रे तत्र उच्यते, उदाहरणं पश्यामः। मूले पश्यन्तु। संवोढुः स्वं सांवहित्रं, रूपं किं साधनीयं? सांवहित्रं। तर्हि तत्र किं कथयति? व्याख्यातारं पश्यन्तु। संवोढुः स्वम् इति विग्रहप्रदर्शनम् इति कथयति। इदं विग्रहप्रदर्शनमात्रं वर्तते। एवं खलु। तत्र कथयति वहेस्तृचतृन् वा, नाम संवोढुः स्वमिति केवलः विग्रहप्रदर्शितः वर्तते, तावदेव। सम् उपसर्गपूर्वकः तृच प्रत्ययान्तः कः शब्दः सिद्ध्यति? क्षन्तव्यः। समुपसर्गपूर्वकः वः धातोः तृच प्रत्ययः यदि विधीयते तर्हि कः मूलशब्दः सिद्ध्यति? संवोढृ इति। तत् कथं सिद्ध्यति? तत् कथयन्नस्ति अग्रे। कथयति वहेः अनुदात्तत्वात्। एवं खलु। एकाचोपदेशे अनुदात्तात् इति नेट्। नाम त्रिचि परतः एकाच उपदेशे अनुदात्तात् इत्यनेन अत्र इटः अप्राप्तिः जायमाना आसीत्। वः धातोः परतस्य आर्धधातुकस्य तृचः इडागमस्य निषेधः जायमानः आसीत्। यः इडागमः केन वक्तव्यः? आर्धधातुकस्य डबलादेः इत्यनेन वक्तव्यः। एतच्च यत् सूत्रं किम्? एकाच उपदेशेऽनुदात्ता, तच्च अस्माभिः तिङन्तेषु पठिष्यते। तिङन्तप्रकरणे अस्य सूत्रस्य स्पष्टता भविष्यति। तर्हि अत्र उच्यते इति नेट्, नाम प्रकृते अत्र इट् न भवति, परन्तु प्रकृते एतेन इट् विधीयते। तदर्थमिदं वार्तिकं खलु आरब्धं वर्तते। कथयति तर्हि का स्थितिः आगता एतावता? सं वः, रूपं किं निर्मातव्यं? सांवहित्रम् इति। तर्हि का स्थितिः आगता? सं वः तृच अण्। एवं खलु। तृच अथवा तृन्, तस्य तृ इति अवशिष्यते। कथयति ढत्व धत्व ष्टुत्व ढलोपाः। नाम ढत्व, होढः इत्यनेन ढकार, हकारस्य ढकारः भवति। का स्थितिः जाता? सं वढ्
तृ अण अ तदनन्तरं धत्व तत्र झषस्ततोर्धोधः एतेन सूत्रेण तत्र तृचि विद्यमानः यः तकारः तस्य धत्वं भवति, नाम धकारादेशः भवति। अतः सं वढ् ततश्च सं वढ् धृ अण तकारस्य धकारः खलु जातः। ततः ष्टुत्वं ष्टुनाष्टुः इत्यनेन तत्र धकारस्य ढकारः धृ नाम तृच् इत्यत्र तकारस्य यः धकारः कृतः खलु तस्य स्थाने पुनः ढकारः सं वढ् ढृ अण ढलोपः कथयति। धत्व ष्टुत्व ढलोपः अन्तिमं कार्यं किम् अग्रिमं कार्यं किं ढलोपः नाम ढोढेलोपः ढकारे परे ढकारः लुप्यते। का स्थितिः जाता संवढ्र अण संवढ्र अण इत्यवस्थायाम् अग्रे कथयति स हि वहोरोदवर्णस्य इत्योत्वम्। एतेन सूत्रेण वः इति धातोः वकारोत्तरवर्ती यः अकारः तस्य स्थाने ओकारादेशः भवति। का स्थितिः जाता सं वोढ्र अण एवं खलु। ततः इडागमः अपि भवति अत्र। सांवहित इडागमात् पूर्वं प्रकृते आदिवृद्धिः एवं वा। एषा रूपसिद्धिस्तु संवोढुः इत्यस्य उक्ता वा इति भाति। संवोढुः इति सत्यम् अस्तु आगच्छन्तु तर्हि अत्रैव। अण न स्वीकृतः अस्ति एतावता अस्माभिः। मया आरम्भादेव अण स्वीकृतः खलु तन्मास्तु। संवोढुः इति पञ्चम्यन्तं यत् इति षष्ठ्यन्तं यत् श्रूयते खलु उदाहरणे किं संवोढुः सांवहित्रम् इति तत्र संवोढुः तत् संवोढ्र इति शब्दस्य रूपसिद्धिः उक्ता अस्ति एतावता तावदेव। स हि वहोरोदवर्णस्य इत्यनेन ओत्वं क्रियते संवोढ्र इति साध्यते ऋकारान्तः एतः शब्दः। तर्हि यथा षष्ठीविभक्तेः एकवचने मातृशब्दस्य अथवा पितृशब्दस्य मातुः पितुः इत्येवं रूपाणि भवन्ति तद्वत् संवोढ्र इति शब्दस्य षष्ठीविभक्तेः एकवचने संवोढुः इति रूपं भवति। यथा तत्र नाम प्रथमाविभक्तेः एकवचने कथं रूपं संवोढा यथा कर्ता तद्वत् षष्ठ्यां संवोढुः इति ऋकारान्तवत् शब्दः अत्र समर्थव्यः। तर्हि संवोढ्र इति शब्दस्य रूपसिद्धिः एतावता उक्ता। ततः इदानीम् अण कस्मिन् विग्रहे संवोढः संवोढुः स्वम् अर्थात् तस्य इदम् इत्येव अयम् अर्थः अत्र। तच्छब्दवाच्यः संवोढ्र इदं शब्दवाच्यः वाच्यं स्वम् तच्छब्दवाच्यः संवोढः इदं शब्दवाच्यं स्वम् अतः संवोढुः स्वम् इति। संवोढः कः भवति पतिः भर्ता सः भवति संवोढा। तस्य स्वं स्वं नाम स्वकीया सम्पत् अथवा सम्पत्तिः। इदानीम् अग्रे कार्यम् अस्माभिः अत्र रूपसिद्धिः तु का सांवहित्रम् इति वर्तते। संवोढ्र इति न परन्तु सांवहित्रम् इत्यस्य अवगमनाय संवोढ्र शब्दस्य रूपसिद्धिः आदौ स्पष्टा अपेक्षिता भवति। अतः एव व्याख्यात्रा सा रूपसिद्धिः आदौ अस्माकं कृते बोधिता। ततः परमेव अत्र किं वक्तुम् इष्यते ग्रन्थकारेण इति विषयः स्पष्टतां याति। समीचीनं। कथयति ढत्वादीनाम् असिद्धत्वात् अलौकिके एव विग्रहवाक्ये पूर्वम् इट्
एवं खलु, नाम प्रकृते ढोढे लोपः, झषस्तथोर्धोधः, एवं खलु, अपि च ढत्वं होढः इत्यादीनि यानि सूत्राणि सन्ति तेषाम् असिद्धत्वात्, एवं खलु। अलौकिकविग्रहवाक्ये एव संवोढुः स्वम् इति तु लौकिकविग्रहः। अलौकिकविग्रहः कथं? संवोढृ ङस् अण, एवं खलु, नाम तद्धितानां यथा विग्रहः भवति तथा। तत्र अलौकिकविग्रहवाक्ये एव पूर्वम् इट्, अलौकिकविग्रहवाक्येपि अत्र पूर्वं सम् धातुः, सम् उपसर्गः, वः धातुः च स्थापनीयः। तत्र ढत्वादिनाम् असिद्धत्वात् पूर्वमेव इडागमः भवति। केन? अनेन वार्तिकेन। वार्तिकं किं? वहेस्तुरणिट् च इति, यतः एषः विषयः सपादसप्ताध्याय्याः इति भाति। यदि इट् प्रकरणस्य अयं विषयः तर्हि अपि असिद्धत्वमेव, यतः ढत्वादयः ये सन्ति ते ततः पश्चादेव अष्टाध्याय्यां वर्तन्ते, अतः ततः पूर्वमेव प्रकृते इडागमः भवति। समीचीनम्। इडागमः यदि जातः तर्हि का स्थितिः? सं वह इ तृ। इडागमः यदि जातः तर्हि प्रकृते होढः, एवं खलु, सांवहित्रम् इति खलु। तर्हि तत्र ढत्वादिनाम् असिद्धत्वात् खलु इडागमः आदौ प्रवर्तते। यदि इडागमः जातः तर्हि तत्र होढः इत्यादयः विधयः न प्रवर्तन्ते, एवं खलु। किमुच्यते? हकारस्य ढकारादेशः भवति झलि परतः पदान्ते च। पदान्तत्वं नास्ति, झल् परतः अस्ति वा? नास्ति। इडागमद्वारा तत्र इट् खलु लब्धः। इट् तु झल् प्रत्याहारेणान्तर्भवति, स तु कश्चन स्वरः। अतः इड् लब्धः। असिद्धत्वात् इटः यदि प्रवृत्तिः पूर्वं जाता तर्हि ढत्वं न भवति। तन्न भवति यदि, तर्हि धत्वं ष्टुत्वं ढलोपादिकम् अपि प्रकृते न प्रवर्तते। तेन किं? तेन सं वह इ तृ, संवहितृ अण आदिवृद्धिः, सांवहितृ अ, साम् इत्यत्रमकारस्य अनुस्वारः, एवं खलु, वापदान्तस्य सांवहितृ अ। इदानीं तृ इत्यत्र यः ऋवर्णः तस्य रेफः, सांवहितृ अ, सांवहित्रा, ततः सु अं पूर्वरूपादिकं विधाय सांवहित्रम् इति रूपं सिद्धं भवति। व्याख्यात्रा किमपि अन्यदपि उच्यमानमस्ति। कथयति? ततो निमित्ताभावान्न ढत्वादि। सत्यं सत्यं सत्यम्। इडागमः यदि कृतः तर्हि झल्परकत्वं होढः इत्यस्य सूत्रस्य कृते यदपेक्षितं तन्न खलु लभ्यते। झल् यदि परतः नास्ति तर्हि ढत्वादयः, ढत्वं न प्रवर्तते। ढत्वं यदि न प्रवृत्तं तर्हि अन्यानि अपि कार्याणि तत्र नैव भवन्ति इति। अतः पश्यन्तु, एकं पूर्वत्र सिद्धं कथं सर्वत्र व्यवस्थां करोति इति अतीव वैलक्षण्यं, कियत् चिन्तनम् आचार्येण कृतं स्यात्, कियतां शब्दानां युगपत् विभिन्नाः व्यवस्थाः दृष्ट्वा चिन्तनं कृतं स्यात् इति धन्याः वयं तादृश ऋषेः शास्त्रस्य अध्येतारः। अस्तु, तर्हि सांवहित्रम् इति रूपं साधितं। संवोढुः स्वं नाम पत्युः यत् स्वकीयं वर्तते तत् उच्यते, नाम तस्येदमित्येव अर्थः अत्र। तत् सांवहित्रम् इत्युच्यते। ततः
अग्रे वार्तिकान्तरं वर्तते, वार्तिकं च वर्तते एवं, वार्तिकमादौ पठ्यते अग्निधः शरणे रण्भत्वं च इति। सम्यक्। वार्तिके प्रथमं पदं वर्तते अग्निधः, पञ्चमी विभक्तेः एकवचनं भवति। अग्निध् इति धकारान्तः शब्दः तत्र बोध्यः। शरणे सप्तम्यन्तं पदं भवति। रण् प्रथमान्तं, भत्वं प्रथमान्तं च इति अव्ययपदं भवति। इमानि पदानि अस्मिन् तत्र वार्तिके वर्तन्ते। वार्तिकस्य अर्थः ज्ञेयः। व्याख्याता किं कथयति तत् पश्यामः। वार्तिकमिदं सत्यं, वार्तिकमिदं मूलं दृष्ट्वा विज्ञायते। ततः परं शरणम् वार्तिकस्य अर्थं करोति। शरणम् इत्यर्थे अग्निच्छब्दात्, सन्धिवशात् तथा लिखितवान्, वस्तुतः शब्दः कः, अग्निध् धकारान्तः, अत एव तत्र अग्निधः शरणे अग्निधः इत्युक्तं मूले। अग्निधशब्दात् षष्ठ्यन्तात् रण इति प्रत्ययः, एवं खलु। तस्मिन् परे भत्वं च वक्तव्यमित्यर्थः। नाम तस्मिन् रणि परतः, सः रणप्रत्ययः यदा परतः भवति सः णित्, तस्य र इत्येव अवशिष्यते, णकारस्तु इति समुन्नत्वात् लुप्यते। भत्वं नाम भसंज्ञा भवति इति अर्थः, इति अस्य वार्तिकस्य अर्थः भवति। तर्हि शरणम् इत्यनेन किं ग्राह्यं तद्व्याख्याता अग्रे कथयति। शरणं गृहं, तर्हि तस्य गृहं नाम इदं पदवाच्यम् अत्र शरणं वर्तते इत्यर्थः, नाम गृहं वर्तते इत्यर्थः। समीचीनम्। उदाहरणं द्रष्टव्यं वर्तते। तत्र उदाह्रियते अग्निम् इन्धे अग्नीदिति। मूले नाम आदौ अग्नीध् इत्यस्य रूपसिद्धिं कथयति। किं नाम अग्नीध् इति। अग्निम् इन्धे, इन्धि इति धातुः भवति, इन्धि इति अवशिष्यते। इन्धे इति लट्लकारस्य तत्र प्रथमपुरुषस्य एकवचनस्य इदं क्रियापदं भवति। अत्र ञिन्धि ञि इति तस्य इतसंज्ञा भवति, इन्ध इति अवशिष्यते। ञिन्धि दीप्तौ इति धातुः भवति। तर्हि अग्निम् इन्धे यः सः अग्नीत् भवति। अग्नीत् इति चर्त्ववशात् तकारः श्रूयते, मूलशब्दः तु तत्र अग्नीध् इति वर्तते, एवं खलु, धकारान्तः, एवं खलु। अग्रे कथयति ऋत्विग्विशेषोऽयं, ऋग्वेदसम्बद्धः, ऋग्वेदाख्यः अथवा ऋग्वेदयागपरकः अथवा ऋग्वेदाख्यः प्रधानः पुरुषः, ऋग्वेदसम्बद्धः प्रधानपुरुषः ऋत्विग् इत्युच्यते खलु, एवं खलु। पुरोहितः सामान्येन अर्थः अत्र गृहीतुं शक्यः। अग्रे इन्धे इति धातुसम्बद्धं विशेषम् अग्रे अपि कथयति। अग्रे साधयिष्यति च एतद्रूपं, तत्सर्वं वयम् अग्रिमे उदाहरणे, अग्रिमे पाठे द्रक्ष्यामः। अद्यतनपाठे तावत् एतावानेव विचारः अत्र उपसंह्रियते। मङ्गलं क्रियते। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च अस्माकं क्रमे तद्धितेषु शैशिकप्रकरणस्यास्य
पञ्चत्रिंशः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।